ॐ श्री गणेशाय नमः। श्रीरवलनाथाय नमः। श्रीकेदारकवचम् अथ ध्यानम्। केयूरादिविभूषितैः रत्नाङ्कितैः सुन्दरम् नानाहारविचित्रपन्नगयुतैर्हेमाम्बरैर्मण्डितम् हस्ताभ्यां धृतखड्गपात्रडमरु शूलं सदा बिभ्रतम् वाजीवाहनदैत्यदर्पदलनं केदारमीशं भजे। अथ कवचम्। ॐ केदारः पूर्वतः पातु चाग्नेयाम्रवलेश्वरः दक्षिणे वारिजाक्षस्तु नैऋत्यां रक्षसूदनः पश्चिमे पन्नगेशश्च वायव्यां दैत्यनाशकः उत्तरे उत्तरेशश्च ईशान्याम् ईश एव च ऊर्ध्वं गङ्गाधरः पातु धरायां च त्रिविक्रमः एवं दश दिशोऽन्यस्य पश्चादङ्गेषु विन्यसेत् शिखायां रेणुकानाथो मस्तके भाललोचनः भालं मे रक्ष भगवन् भ्रूर्मध्ये मेदिनीपतिः नेत्रयोर्ज्योतिनाथश्च कर्णयो कीर्तिवर्धनः कुण्डलीनाकपोलौ च नासिकां विघ्ननाशनः ओष्ठद्वयो उमानाथो दन्तयोर्धरणीधरः जिह्वायां वेदजिह्वश्च हनुश्च हनुमत्प्रियः ग्रीवायां नीलकण्ठश्च स्कन्धौ स्कन्दप्रियङ्करः बाहो शस्त्रभृतां श्रेष्ठो हस्ते डमरुधारकः हृदयं विश्वनाथश्च उदरं मे जनप्रियः नाभिं पातु गुहावासो कटिमध्ये कपालभित् गुह्ये गुह्यनिवासश्च उरुभ्यां मोक्षवाहनः जान्मोर्जन्नुसुताधारे जङ्घयोर्जङ्गनोद्वलीन् गुल्फयो गूढकरतात्मा पादयोः पदमन्वितः नखेषु रोमकूपेषु व्यापकः सर्वसन्धिषु अग्रतः पातु मे खड्गी पृष्ठतः पातु शूलवान् पातु मां पात्रधारी च वातपित्तकफादिषु जले जलधरः पातु स्थले स्थाणु सनातनः महार्णवे महादुर्गे अग्निचोरभयेषु च शस्त्रक्षतेषु यो रक्षेत् रत्नासुरनिबर्हणः सुप्तिप्रमादविपदैः रक्ष मां गिरिवासकः य इदं कवचं दिव्यं केदारस्य महात्मनः पठन्ति शृण्वते वाणी सर्वपापैः प्रमुच्यते। ॐ केदारः पूर्वतः पातु चाग्नेयाम्रवलेश्वरः दक्षिणे वारिजाक्षस्तु नैऋत्यां रक्षसूदनः पश्चिमे पन्नगेशश्च वायव्यां दैत्यनाशकः उत्तरे उत्तरेशश्च ईशान्यां ईश एव च ऊर्ध्वं गङ्गाधरः पातु धरायां च त्रिविक्रमः
एवं दशदिशोऽन्यस्य पश्चादङ्गेषु विन्यसेत् शिखायां रेणुकानाथो मस्तके भाललोचनः भालं मे रक्ष भगवन् भ्रूर्मध्ये मेदिनीपतिः नेत्रयोर्ज्योतिनाथश्च कर्णयो कीर्तिवर्धनः कुण्डलीनाकपोलौ च नासिकां विघ्ननाशनः ओष्ठद्वयो उमानाथो दन्तयोर्धरणीधरः जिह्वायां वेदजिह्वश्च हनुश्च हनुमत्प्रियः ग्रीवायां नीलकण्ठश्च स्कन्धौ स्कन्दप्रियङ्करः बाहो शस्त्रभृतां श्रेष्ठो हस्ते डमरुधारकः हृदयं विश्वनाथश्च उदरं मे जनप्रियः नाभिं पातु गुहावासो कटिमध्ये कपालभित् गुह्ये गुह्यनिवासश्च उरुभ्यां मोक्षवाहनः जान्मोर्जन्नुसुताधारे जङ्घयोर्जङ्गनोद्वलीन् गुल्फयो गूढकरतात्मा पादयोः पदमन्वितः नखेषु रोमकूपेषु व्यापकः सर्वसन्धिषु अग्रतः पातु मे खड्गी पृष्ठतः पातु शूलवान् पातु मां पात्रधारी च वातपित्तकफादिषु जले जलधरः पातु स्थले स्थाणु सनातनः महार्णवे महादुर्गे अग्निचोरभयेषु च शस्त्रक्षतेषु यो रक्षेत् रत्नासुरनिबर्हणः सोक्तिप्रमादविपदैः रक्ष मां गिरिवासकः यैदं कवचं दिव्यं केदारस्य महात्मनः पठन्ति शृण्वते वाणी सर्वपापैः प्रमुच्यते ॐ केदारः पूर्वतः पातु चाग्नेयाम्रवलेश्वरः दक्षिणे वारिजाक्षस्तु नैऋत्यां रक्षशूदनः पश्चिमे पन्नगेशश्च वायव्यां दैत्यनाशकः उत्तरे उत्तरेशश्च ईशान्याम् ईश एव च ऊर्ध्वं गङ्गाधरः पातु धरायां च त्रिविक्रमः एवं दशदिशोऽन्यस्य पश्चादङ्गेषु विन्यसेत् शिखायां रेणुकानाथो मस्तके भाललोचनः भालं मे रक्ष भगवन् भ्रूर्मध्ये मेदिनीपतिः नेत्रयोर्ज्योतिनाथश्च कर्णयो कीर्तिवर्धनः कुण्डलीनाकपोलौ च नासिकां विघ्ननाशनः ओष्ठद्वयो उमानाथो दन्तयोर्धरणीधरः जिह्वायां वेदजिह्वश्च हनुश्च हनुमत्प्रियः ग्रीवायां नीलकण्ठश्च स्कन्धौ स्कन्दप्रियङ्करः बाहो शस्त्रभृतां श्रेष्ठो हस्ते डमरुधारकः हृदयं विश्वनाथश्च उदरं मे जनप्रियः नाभिं पातु गुहावासो कटिमध्ये कपालभित् गुह्ये गुह्यनिवासश्च उरुभ्यां मोक्षवाहनः जान्मोर्जन्नुसुताधारे जङ्घयोर्जङ्गनोद्वलीन् गुल्फयो गूढकरतात्मा पादयोः पद
पदमन्वितः नखेषु रोमकूपेषु व्यापकः सर्वसन्धिषु अग्रतः पातु मे खड्गी पृष्ठतः पातु शूलवान् पातु मां पात्रधारी च वातपित्तकफादिषु जले जलधरः पातु स्थले स्थाणु सनातनः महार्णवे महादुर्गे अग्निचोरभयेषु च शस्त्रक्षतेषु यो रक्षेत् रत्नासुरनिबर्हणः सोक्तिप्रमादविपदैः रक्ष मां गिरिवासकः यैदं कवचं दिव्यं केदारस्य महात्मनः पठन्ति शृण्वते वाणी सर्वपापैः प्रमुच्यते ॐ केदारः पूर्वतः पातु चाग्नेयाम्रवलेश्वरः दक्षिणे वारिजाक्षस्तु नैऋत्यां रक्षशूदनः पश्चिमे पन्नगेशश्च वायव्यां दैत्यनाशकः उत्तरे उत्तरेशश्च ईशान्याम् ईश एव च ऊर्ध्वं गङ्गाधरः पातु धरायां च त्रिविक्रमः एवं दश दिशोऽन्यस्य पश्चादङ्गेषु विन्यसेत् शिखायां रेणुकानाथो मस्तके भाललोचनः भालं मे रक्ष भगवन् भ्रूर्मध्ये मेदिनीपतिः नेत्रयोर्ज्योतिनाथश्च कर्णयो कीर्तिवर्धनः कुण्डलीनाकपोलौ च नासिकां विघ्ननाशनः ओष्ठद्वयो उमानाथो दन्तयोर्धरणीधरः जिह्वायां वेदजिह्वश्च हनुश्च हनुमत्प्रियः ग्रीवायां नीलकण्ठश्च स्कन्धौ स्कन्दप्रियङ्करः बाहो शस्त्रभृतां श्रेष्ठो हस्ते डमरुधारकः हृदयं विश्वनाथश्च उदरं मे जनप्रियः नाभिं पातु गुहावासो कटिमध्ये कपालभिः गुह्ये गुह्यनिवासश्च उरुभ्यां मोक्षवाहनः जान्मोर्जन्नुसुताधारी जङ्घयोर्जङ्गनोद्वलीन् गुल्फयो गूढकर्तात्मा पादयोः पदमन्वितः नखेषु रोमकूपेषु व्यापकः सर्वसन्धिषु अग्रतः पातु मे खड्गी पृष्ठतः पातु शूलवान् पातु मां पात्रधारी च वातपित्तकफादिषु जले जलधरः पातु स्थले स्थाणु सनातनः महार्णवे महादुर्गे अग्निचोरभयेषु च शस्त्रक्षतेषु यो रक्षेत् रत्नासुरनिबर्हणः सोक्तिप्रमादविपदैः रक्ष मां गिरिवासकः यैदं कवचं दिव्यं केदारस्य महात्मनः पठन्ति शृण्वते वाणी सर्वपापैः प्रमुच्यते ॐ केदारः पूर्वतः पातु चाग्नेयाम्रवलेश्वरः दक्षिणे वारिजाक्षस्तु नैऋत्यां रक्षशूदनः पश्चिमे पन्नगेशश्च वायव्यां दैत्यनाशकः उत्तरे उत्तरेशश्च ईशान्याम् ईश एव च ऊर्ध्वं
ऊर्ध्वं गङ्गाधरः पातु धरायां च त्रिविक्रमः एवं दश दिशोऽन्यस्य पश्चादङ्गेषु विन्यसेत् शिखायां रेणुकानाथो मस्तके भाललोचनः भालं मे रक्ष भगवन् भ्रूर्मध्ये मेदिनीपतिः नेत्रयोर्ज्योतिनाथश्च कर्णयो कीर्तिवर्धनः कुण्डलीनाकपोलौ च नासिकां विघ्ननाशनः ओष्ठद्वयो उमानाथो दन्तयोर्धरणीधरः जिह्वायां वेदजिह्वश्च हनुश्च हनुमत्प्रियः ग्रीवायां नीलकण्ठश्च स्कन्धौ स्कन्दप्रियङ्करः बाहो शस्त्रभृतां श्रेष्ठो हस्ते डमरुधारकः हृदयं विश्वनाथस्य उदरं मे जनप्रियः नाभिं पातु गुहावासो कटिमध्ये कपालभिः गुह्ये गुह्यनिवासश्च उरुभ्यां मोक्षवाहनः जान्मोर्जन्नुसुताधारे जङ्घयोर्जङ्गनोद्वलीन् गुल्फयो गूढकरतात्मा पादयोः पदमन्वितः नखेषु रोमकूपेषु व्यापकः सर्वसन्धिषु अग्रतः पातु मे खड्गी पृष्ठतः पातु शूलवान् पातु मां पात्रधारी च वातपित्तकफादिषु जले जलधरः पातु स्थले स्थाणु सनातनः महार्णवे महादुर्गे अग्निचोरभयेषु च शस्त्रक्षतेषु यो रक्षेद् रत्नासुरनिबर्हणः सोक्तिप्रमादविपदैः रक्ष मां गिरिवासकः यैदं कवचं दिव्यं केदारस्य महात्मनः पठन्ति शृण्वते वाणी सर्वपापैः प्रमुच्यते ॐ केदारः पूर्वतः पातु चाग्नेयाम्रवलेश्वरः दक्षिणे वारिजाक्षस्तु नैऋत्यां रक्षशूदनः पश्चिमे पन्नगेशश्च वायव्यां दैत्यनाशकः उत्तरे उत्तरेशश्च ईशान्याम् ईश एव च ऊर्ध्वं गङ्गाधरः पातु धरायां च त्रिविक्रमः एवं दश दिशोऽन्यस्य पश्चादङ्गेषु विन्यसेत् शिखायां रेणुकानाथो मस्तके भाललोचनः भालं मे रक्ष भगवन् भ्रूर्मध्ये मेदिनीपतिः नेत्रयोर्ज्योतिनाथश्च कर्णयो कीर्तिवर्धनः कुण्डलीनाकपोलौ च नासिकां विघ्ननाशनः ओष्ठद्वयो उमानाथो दन्तयोर्धरणीधरः जिह्वायां वेदजिह्वश्च हनुश्च हनुमत्प्रियः ग्रीवायां नीलकण्ठश्च स्कन्धौ स्कन्दप्रियङ्करः बाहो शस्त्रभृतां श्रेष्ठो हस्ते डमरुधारकः हृदयं विश्वनाथस्य उदरं मे जनप्रियः नाभिं पातु गुहावासो कटिमध्ये कपालभिः गुह्ये गुह्यनिवासश्च उरुभ्यां मोक्षवाहनः जान्मोर्जन्नुसुताधारे
जङ्घयोर्जङ्गनोद्वलीन् गुल्फयो गूढकरतात्मा पादयोः पदमन्वितः नखेषु रोमकूपेषु व्यापकः सर्वसन्धिषु अग्रतः पातु मे खड्गी पृष्ठतः पातु शूलवान् पातु मां पात्रधारी च वातपित्तकफादिषु जले जलधरः पातु स्थले स्थाणु सनातनः महार्णवे महादुर्गे अग्निचोरभयेषु च शस्त्रक्षतेषु यो रक्षेद् रत्नासुरनिबर्हणः सोक्तिप्रमादविपदैः रक्ष मां गिरिवासकः य इदं कवचं दिव्यं केदारस्य महात्मनः पठन्ति शृण्वते वाणी सर्वपापैः प्रमुच्यते ॐ केदारः पूर्वतः पातु चाग्नेयाम्रवलेश्वरः दक्षिणे वारिजाक्षस्तु नैऋत्यां रक्षशूदनः पश्चिमे पन्नगेशश्च वायव्यां दैत्यनाशकः उत्तरे उत्तरेशश्च ईशान्याम् ईश एव च ऊर्ध्वं गङ्गाधरः पातु धरायां च त्रिविक्रमः एवं दश दिशोऽन्यस्य पश्चादङ्गेषु विन्यसेत् शिखायां रेणुकानाथो मस्तके भाललोचनः भालं मे रक्ष भगवन् भ्रूर्मध्ये मेदिनीपतिः नेत्रयोर्ज्योतिनाथश्च कर्णयो कीर्तिवर्धनः कुण्डलीनाकपोलौ च नासिकां विघ्ननाशनः ओष्ठद्वयो उमानाथो दन्तयोर्धरणीधरः जिह्वायां वेदजिह्वश्च हनुश्च हनुमत्प्रियः ग्रीवायां नीलकण्ठश्च स्कन्धौ स्कन्दप्रियङ्करः बाहो शस्त्रभृतां श्रेष्ठो हस्ते डमरुधारकः हृदयं विश्वनाथश्च उदरं मे जनप्रियः नाभिं पातु गुहावासो कटिमध्ये कपालभिः गुह्ये गुह्यनिवासश्च उरुभ्यां मोक्षवाहनः जान्मोर्जन्नुसुताधारे जङ्घयोर्जङ्गनोद्वलीन् गुल्फयो गूढकरतात्मा पादयोः पदमन्वितः नखेषु रोमकूपेषु व्यापकः सर्वसन्धिषु अग्रतः पातु मे खड्गी पृष्ठतः पातु शूलवान् पातु मां पात्रधारी च वातपित्तकफादिषु जले जलधरः पातु स्थले स्थाणु सनातनः महार्णवे महादुर्गे अग्निचोरभयेषु च शस्त्रक्षतेषु यो रक्षेद् रत्नासुरनिबर्हणः सोक्तिप्रमादविपदैः रक्ष मां गिरिवासकः य इदं कवचं दिव्यं केदारस्य महात्मनः पठन्ति शृण्वते वाणी सर्वपापैः प्रमुच्यते ॐ केदारः पूर्वतः पातु चाग्नेयाम्रवलेश्वरः दक्षिणे वारिजाक्षस्तु नैऋत्यां रक्षशूदनः पश्चिमे पन्नगेशश्च वायव्यां दैत्यनाशकः
उत्तरे उत्तरेशश्च ईशान्याम् ईश एव च ऊर्ध्वं गङ्गाधरः पातु धरायां च त्रिविक्रमः एवं दश दिशोऽन्यस्य पश्चादङ्गेषु विन्यसेत् शिखायां रेणुकानाथो मस्तके भाललोचनः भालं मे रक्ष भगवन् भ्रूर्मध्ये मेदिनीपतिः नेत्रयोर्ज्योतिनाथश्च कर्णयो कीर्तिवर्धनः कुण्डलीनाकपोलौ च नासिकां विघ्ननाशनः ओष्ठद्वयो उमानाथो दन्तयोर्धरणीधरः जिह्वायां वेदजिह्वश्च हनुश्च हनुमत्प्रियः ग्रीवायां नीलकण्ठश्च स्कन्धौ स्कन्दप्रियङ्करः बाहो शस्त्रभृतां श्रेष्ठो हस्ते डमरुधारकः हृदयं विश्वनाथश्च उदरं मे जनप्रियः नाभिं पातु गुहावासो कटिमध्ये कपालभिर् गुह्ये गुह्यनिवासश्च उरुभ्यां मोक्षवाहनः जान्मोर्जन्नुसुताधारे जङ्घयोर्जङ्गनोद्वलीन् गुल्फयो गूढकरतात्मा पादयोः पदमन्वितः नखेषु रोमकूपेषु व्यापकः सर्वसन्धिषु अग्रतः पातु मे खड्गी पृष्ठतः पातु शूलवान् पातु मां पात्रधारी च वातपित्तकफादिषु जले जलधरः पातु स्थले स्थाणु सनातनः महार्णवे महादुर्गे अग्निचोरभयेषु च शस्त्रक्षतेषु यो रक्षेद् रत्नासुरनिबर्हणः सोक्तिप्रमादविपदैः रक्ष मां गिरिवासकः यैदं कवचं दिव्यं केदारस्य महात्मनः पठन्ति शृण्वते वाणी सर्वपापैः प्रमुच्यते ॐ केदारः पूर्वतः पातु चाग्नेयाम्रवलेश्वरः दक्षिणे वारिजाक्षस्तु नैऋत्यां रक्षशूदनः पश्चिमे पन्नगेशश्च वायव्यां दैत्यनाशकः उत्तरे उत्तरेशश्च ईशान्याम् ईश एव च ऊर्ध्वं गङ्गाधरः पातु धरायां च त्रिविक्रमः एवं दश दिशोऽन्यस्य पश्चादङ्गेषु विन्यसेत् शिखायां रेणुकानाथो मस्तके भाललोचनः भालं मे रक्ष भगवन् भ्रूर्मध्ये मेदिनीपतिः नेत्रयोर्ज्योतिनाथश्च कर्णयो कीर्तिवर्धनः कुण्डलीनाकपोलौ च नासिकां विघ्ननाशनः ओष्ठद्वयो उमानाथो दन्तयोर्धरणीधरः जिह्वायां वेदजिह्वश्च हनुश्च हनुमत्प्रियः ग्रीवायां नीलकण्ठश्च स्कन्धौ स्कन्दप्रियङ्करः बाहो शस्त्रभृतां श्रेष्ठो हस्ते डमरुधारकः हृदयं विश्वनाथश्च उदरं मे जनप्रियः नाभिं पातु गुहावासो कटिमध्ये कपालभिर् गुह्ये गुह्यनिवासश्च
उरुभ्यां मोक्षवाहनः जान्मोर्जन्नुसुताधारे जङ्घयोर्जङ्गनोद्वलीन् गुल्फयो गूढकरतात्मा पादयोः पदमन्वितः नखेषु रोमकूपेषु व्यापकः सर्वसन्धिषु अग्रतः पातु मे खड्गी पृष्ठतः पातु शूलवान् पातु मां पात्रधारी च वातपित्तकफादिषु जले जलधरः पातु स्थले स्थाणु सनातनः महार्णवे महादुर्गे अग्निचोरभयेषु च शस्त्रक्षतेषु यो रक्षेत् रत्नासुरनिबर्हणः सुप्तिप्रमादविपदैः रक्ष मां गिरिवासकः य इदं कवचं दिव्यं केदारस्य महात्मनः पठन्ति शृण्वते वाणी सर्वपापैः प्रमुच्यते।